श्री षडेश्वर स्तोत्रम् श्री गणेशाय नमः। ओम अस्य श्री षडेश्वर स्तोत्रस्य दशरथऋषिः षडेश्वरो देवता विष्णुः छन्दः षडेश्वर प्रीत्यर्थे जपे विनियोगः। दशरथ उवाच पूर्णोऽन्तकोरग्रयमोऽथ बभ्रुः कृष्णः शरीः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडा तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषो रवीन्द्रा गन्धर्व विद्याधर पन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। एषाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तराणि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलेर्यवेमाशगुणान्नकाले लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुना तटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्ट तदीयमाये स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। सृष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्थिधारि जुजुहुसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शल्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत् सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तरन्ते। पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रुन्दको यमः सौरिः षडेश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् षडेश्चरकृता पीडा न कदाचित् भविष्यति। श्री षडेश्वर स्तोत्रम् श्री गणेशाय नमः। ओम अस्य श्री षडेश्वर स्तोत्रस्य दशरथऋषिः षडेश्वरो देवता विष्णुः छन्दः षडेश्वर प्रीत्यर्थे जपे विनियोगः। दशरथ उवाच पूर्णोऽन्तकोरग्रयमोऽथ बभ्रुः कृष्णः शरीः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडा तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषो रवीन्द्रा गन्धर्व विद्याधर पन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। एषाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तराणि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलेर्यवेमाशगुणान्नकाले लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुना तटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्ट तदीयमाये स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। सृष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्थिधारि जुजुहुसाममूर्तिस्तस्मै
तस्मै नमः श्री रविनन्दनाय शल्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रेः पशुबान्धवैश्च अखेतु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तरन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रुन्दको यमः सौरिकिशरेश्चरो मन्दः दिप्पलादेन संस्तुतः एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। श्रीशनैश्चरस्तोत्रम् श्रीगणेशाय नमः। ॐ अस्य श्रीशनैश्चरस्तोत्रस्य दशरथऋषिः शनैश्चरो देवता विष्णुः छन्दः शनैश्चरप्रीत्यर्थे जपे विनियोगः। दशरथ उवाच पूर्णोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शरीः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडा तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषो रवीन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरानरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तराणि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलेर्यवेमाशगुणान्नकाले लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुना तटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्ट तदीयमाये स नरः सुखीशा गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। सृष्टा स्वयंभूर्भुवनत्रयस्य प्राता हरीशो हरते पिनाकी एकस्थिधारि जुजुहुसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शल्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रेः पशुबान्धवैश्च अखेतु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तरन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रुन्दको यमः सौरिकिशरेश्चरो मन्दः दिप्पलादेन संस्तुतः एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। श्रीशनैश्चरस्तोत्रम् श्रीगणेशाय नमः। ॐ अस्य श्रीशनैश्चरस्तोत्रस्य दशरथऋषिः शनैश्चरो देवता विष्णुः छन्दः शनैश्चरप्रीत्यर्थे जपे विनियोगः। दशरथ उवाच पूर्णोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शरीः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडा तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषो रवीन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरानरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तराणि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलेर्यवेमाशगुणान्नकाले लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुना तटे च सरस्वती पुण्यजले गुहायां
अस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्ट तदीयमाये स नरः सुखीश गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय सृष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्थिधारि जुजुहुसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत् सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तरन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रुन्दको यमः सौरिशरेश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दशनामानि प्रातरुत्थाय यः पठेत् शरेश्चरकृता पीडा न कदाचित् भविष्यति। श्रीशनैश्चरस्तोत्रम् श्रीगणेशाय नमः। ॐ अस्य श्रीशनैश्चरस्तोत्रस्य दशरथऋषिः शनैश्चरो देवता विष्णुः छन्दः शनैश्चर प्रीत्यर्थे जपे विनियोगः। दशरथ उवाच पूर्णोऽन्तकोरग्रयमोऽथ बभ्रुः कृष्णः शरीः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडा तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषो रवीन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरानरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तराणि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलेर्यवेमाशगुणान्नकाले लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुना तटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्ट तदीयमाये स नरः सुखीश गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। सृष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्थिधारि जुजुहुसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत् सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तरन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रुन्दको यमः सौरिशरेश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दशनामानि प्रातरुत्थाय यः पठेत् शरेश्चरकृता पीडा न कदाचित् भविष्यति। श्रीशनैश्चरस्तोत्रम् श्रीगणेशाय नमः। ॐ अस्य श्रीशनैश्चरस्तोत्रस्य दशरथऋषिः शनैश्चरो देवता विष्णुः छन्दः शनैश्चर प्रीत्यर्थे जपे विनियोगः। दशरथ उवाच पूर्णोऽन्तकोरग्रयमोऽथ बभ्रुः कृष्णः शरीः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडा तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषो रवीन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरानरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तराणि
सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलेर्यवेमाशगुणान्नकाले लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुना तटे च सरस्वती पुण्यजले गुहायाम् यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्ट तदीयमाये स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय सृष्टा स्वयंभूर्भुवनत्रयस्य दाता हरीशो हरते पिनाकी एकस्थिधारिजुजुहुसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत् सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तरन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रुन्दको यमः सौरिषरिश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दश नामानि प्रातरुत्थाय यः पठेत् शरैश्च कृता पीडा न कदाचित् भविष्यति।